श्रीगुरुभ्यो नमः। हरिः ओम् ओम्। अथ पुरुषो ह वै नारायणो कामयत प्रजासृजेयेति। नारायणात् प्राणो जायते, मनः सर्वेन्द्रियाणि च, हं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते, नारायणात् रुद्रो जायते, नारायणादिन्द्रो जायते, नारायणात् प्रजापतयः प्रजायन्ते, नारायणाद्वादशादित्या रुद्रावसवः सर्वाणि छन्दागुंसि। नारायणादेव समुत्पद्यन्ते, नारायणे प्रवर्तन्ते, नारायणे प्रलीयन्ते। ॐ अथ नित्यो नारायणः, ब्रह्मा नारायणः, शिवश्च नारायणः, शक्रश्च नारायणः, या वा पृथिव्यौ च नारायणः, कालश्च नारायणः, दिशश्च नारायणः, ऊर्ध्वश्च नारायणः, अधश्च नारायणः, अन्तर्बहिश्च नारायणः, नारायण एवदगुं सर्वं, यद्भूतं यच्च भव्यम्। निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः, न द्वितीयोऽस्ति कश्चित्, य एवं वेद। स विष्णुरेव भवति, स विष्णुरेव भवति, ॐमित्यग्रे व्याहरेत्, नम इति पश्चात्, नारायणेत्युपरिष्टात्, ॐमित्येकाक्षरम्, नम इति द्वे अक्षरे, नारायणायेति पञ्चाक्षराणि, एतद्वै नारायणस्याष्टाक्षरं पदम्। यो ह वै नारायणस्याष्टाक्षरं पदमध्येति, अनबब्रुवः सर्वमायुरेति, विन्दते प्राजापत्यगुं रायस्पोषं गौपत्यं। ततो मृतत्वमश्नुते, ततो मृतत्वमश्नुत इति, य एवं वेद। प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम्, अकार उकारमकार इति, नानेकधा समभरत्तदेतदोमिति, यमुपामुच्यते योगी जन्मसंसारबन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः, वैकुण्ठभुवनलोकं गमिष्यति, तदिदं पदं पुण्डरीकं विज्ञानघनं, तस्मात् तदिदावन्मात्रं, ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो, सर्वभूतस्थमेकं नारायणं, कारणरूपमकारपरब्रह्मो।
एतदधर्वशिरो यो धीते प्रातरधियानो रात्रिकृतं पापं नाशयति सायमधियानो दिवसकृतं पापं नाशयति माध्यन्दिनमादित्या विमुखो धियानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषद् ॐ शान्तिः शान्तिः शान्तिः।